निरंजन रेकॉर्डिंग आरम्भ अस्तु। येनाक्षरसमां नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं सूक्तिः परिभाषितान्तकमति यद्विरच्यते श्रोत्रादन्ति च नैर्गुण्ये महर्षि तोष्टूयमानो विजयतरा। अस्तु, इदानीं सर्वेभ्यः पुनरेकवारम् अत्र पुनः स्वागतमस्ति। सप्ताहारम्भः। वयं गतसप्ताहस्य एकेन सूत्रेण सह अद्यतनवर्गस्य आरम्भं कुर्मः। तत्र गतसप्ताहे वयम् आरम्भं कृतवन्तः एतत् सूत्रं। तत्र आसु युव एतत् अस्ति खलु, किं किम् आसु यु वपि रपि त्रपिश्च त्रपि चमश्च इति सूत्रं वयं दृष्टवन्तः, आरब्धवन्तः। तस्य वयं ज्ञातवन्तः तत्र सु यु वपि रपि त्रपि चम एतेभ्यः धातुभ्यः तत्र ण्यत् इति प्रत्ययस्य निपातनमस्ति। तत्र ण्यत् प्रत्ययः तत्र विधीयते इति उक्तं तत्र अस्माभिः। तदनन्तरं पुनः तत्रपि आसाव्यम् इति रूपमपि अस्माभिः दृष्टम्। आसाव्यम् इति रूपम् अस्माभिः दृष्टं। तत्र सुधातोः रूपम् अस्माभिः दृष्टं। तदनन्तरं तत्रापि अहम् उक्तवान् तत्र किमस्ति, तत्र अचो यत् इति यत् भवितुमर्हति तत्र ण्यत् अनेन सूत्रेण विधीयते इति उक्तम्। तत्र द्वितीयं रूपमस्ति यु धातु। यु धातु यु मिश्रणे इति अस्ति। यु मिश्रणे इति धातु अस्ति तत्र। तस्य एवं तस्मात् रूपं भवति याव्यम् इति। समानमेव अत्रापि अस्ति। यु इति धातु, यु मिश्रणे इति धातु। तस्मात् पश्यामः वयं। पश्यतु, यौति युतः युवन्ति इति रूपं भवति। यु मिश्रणे अमिश्रणे च इति तत्र अदादिप्रकरणे अस्ति। अदादिप्रकरणे अयं धातुः वर्तते। परस्मैपदी सकर्मकधातु सेट् अस्ति। यौति युतः युवन्ति इति सिद्धरूपं भवति तस्य। तर्हि एतस्य धातोः तत्र एवं कथं भवति रूपम् इति वयं पश्यामः। यु मिश्रणे इति धातु, यु मिश्रणे इति धातोः तत्र किं भवति, यु इति तस्मात् ऋहलोर्ण्यत् इति सूत्रेण ण्यत् प्रत्ययः भवति। ण्यत् प्रत्ययः भवति। तर्हि यु अनन्तरं ण्यत् प्रत्यये वयं जानीमः तत्र अनुबन्धलोपे सति यु य इति भवति। यु य इति भवति। तदनन्तरं पुनः किं भवति, अचुञिणिति इति वृद्धि भवति। नित् अस्ति खलु, तर्हि वृद्धि भवति चेत् किं भवति, यौ इति भवति रूपम्। अनन्तरं य इति भवति, यौ य इति भवति। वान्तोयि प्रत्यये इति सूत्रं वयं जानीमः। वान्तोयि प्रत्ययम् इति सूत्रेण यौ इत्यस्य औकारस्य स्थाने आव इति आदेशः। एतद् गत शनिवासरे अस्माकं सन्धिवर्गे वयम् एतस्मिन् विषये चर्चां कृतवन्तः। याव इति भवति। याव अनन्तरं तत्र प्रत्ययः याव य मिलित्वा किं भवति, याव्य इति प्रातिपदिकं भवति। याव्य इति प्रातिपदिकं, याव्य इति भवति प्रातिपदिकम्। एवं प्रातिपदिकं भवति। याव्यम् इति अस्ति। तस्मात् सुप्रत्ययः, सुप्रत्यये तदनन्तरम् अम् आदेशे तदनन्तरं पूर्वरूपं। पूर्वरूपे किं रूपं भवति, तत्र याव्यम् इति रूपं भवति। पूर्वरूपे तत्र याव्यम् इति रूपम्। एवं तस्य सिद्धरूपम् अस्ति।
एवं सिद्धरूपं भवति याव्यम् इति रूपं भवति युमिश्रणे इति धातु तस्मात् याव्यम् इति रूपं निष्पद्यते याव्यम् इति रूपं निष्पद्यते तस्मिन् विषये एतदेव वक्तव्यमस्ति तदनन्तरम् अग्रिमधातुः अस्ति तत्र सर्वं दर्शनीयमिति नास्ति परन्तु धातुविषये वयं पश्यामः तत्र अग्रिमधातुः अस्ति वप धातुः अस्ति वप वप इति धातुः अस्ति तत्र डु वप बीजसन्ताने इति धातुपाठे कुत्र भवति तद् पश्यामः वयं पश्यतु अत्र वपति इति रूपं भवन्तः जानन्ति वपति वपतः वपन्ति वपसि वपतः वपथ इति तत्र उभयपदी धातुः अस्ति वपते वपेते वपन्ते इत्यपि रूपमस्ति अनिट् अनन्तरं भुवादिगणे पठितधातुः अस्ति भुवादिगणे अस्ति उभयपदी तत्र वप धातोः तत्र किं भवति तत्र वप धातोः तत्र एवमस्ति तत्र पोरदुबधात् इति सूत्रं तदस्माभिः पूर्वं दृष्टमस्ति प अकार पवर्गान्त धातुः अस्ति खलु तर्हि पोरदुबधात् इति सूत्रेण तत्र यत्तु प्रत्ययः भवितुम् अर्हति तत्र यत्तु प्रत्ययः भवितुम् अर्हति पोरदुबधात् इति सूत्रं तद्गतदिवसेपि वयं तस्मिन् सूत्रविषये वयं चर्चितवन्तः पोरदुबधात् इति सूत्रमस्ति तेन सूत्रेण तत्र किं भवितुम् अर्हति यत्तु प्रत्ययः भवितुम् अर्हति तस्मिन् स्थाने अनेन सूत्रेण ण्यत् प्रत्ययः विधीयते अनेन सूत्रेण ण्यत् प्रत्ययः विधीयते तर्हि तत्र किं भवति वप धातोः एवमेवं ण्यप्रत्ययः डु वप इति धातुः अस्ति डु वप बीजसन्ताने अनुबन्धलोपे वप इति अवशिष्यते अनुबन्धलोपे वप इति तत्र दृश्यते वप इति अस्ति तर्हि तत्र वप इति तत्र प्रक्रिया दर्शनीया नास्ति तत्र वाप्यम् इति रूपं भवति उपधावृद्धिः भवति भवन्तः तदिदानीं कर्तुं शक्नुवन्ति वप इति धातु वप धातोः तत्र किं भवति वप अनन्तरं या इति अस्ति ण्यत् वप या अतः उभधायाः इति दीर्घः तत्र उभधावृद्धिः तर्हि वाप इति भवति वाप या इति भवति मिलित्वा प्रातिपदिकं भवति किं वाप्य इति प्रातिपदिकं भवति तावदेव वाप्य इति प्रातिपदिकं भवति ततः प्रथम एकवचने सुप्रत्यय अमादेशे पूर्वरूपे वाप्यम् इति रूपं भवति वाप्यम् इति रूपं भवति राइट तदनन्तरम् अग्रिमधातुः अस्ति रपि इति अत्र दत्तमस्ति रप व्यक्तायां वाचि इति धातुः अस्ति कः धातुः अस्ति रप व्यक्तायां वाचि इति अस्ति एकनिमेषः एतत् अस्ति पश्यतु रप धातु एतत् किञ्चित् नवीन धातुः अस्ति अर्थात् सामान्यतः अधिकतया प्रयोगे तु न श्रुतपूर्वः रपति इति प्रयोगः अस्ति रप व्यक्तायां वाचि यदा वदति इत्यर्थे अस्ति रपति रपति इति स्पष्टवाक् इति अस्ति टु टॉक टु स्पीक टु आर्टिकुलेट इति रपति रपतः रपन्ति सः रपति इत्युक्ते सः वदति इत्यर्थः तर्हि रपसि रपथः रपथ रपामि रपावः रपामः इति धातुः अस्ति रप रप व्यक्तायां वाचि परस्मैपदी अस्ति सो एतस्मात् राप्यम् इति रूपं भवति यदा यदा वपु वाप्यमिव रप राप्यं तत्र विवरणं न करिष्यामि भवन्तः जानन्ति इदानीम् अग्रिमधातुः अस्ति किमस्ति त्रप त्रपुषलज्जायाम् इति धातुः अस्ति त्रपुषलज्जायाम् इति अस्ति त्रपूष इति भवति आत्मनेपदी अस्ति त्रपते त्रपेते त्रपन्ते इति लज्जाम् अनुभवति लज्जायाम् इत्यर्थे तत्र लज्जायाम् इत्यर्थे त्रपते त्रपेते त्रपन्ते त्रपसे त्रपेथे त्रपध्वे त्रपे त्रपावहे त्रपामहे इति सिद्धरूपं भवति
तत्र मूलतः अत्र पूष इति धातुः अस्ति तस्मादनुबन्धलोपे किञ्चित् त्रप इति भवति। त्रप धातोः त्राप्यम् इति भवति। त्रप धातोः त्राप्यम् इति अस्ति। तत्र एवमस्ति, यद् सर्वं पोरदुपधाद् इति सूत्रेण यत्तु प्रत्ययः भवितुमर्हति। अत्र पोरदुपधाद् इति यत्तु प्रत्ययः भवितुमर्हति, तस्मिन् स्थाने णित् प्रत्ययः भवति। इतोपि तस्मिन् विषये एकम् अन्तिमम् उदाहरणम् अस्ति। तत्र चमु इति उदाहरणम् अस्ति। च उम इति धातु चमु अदने इति अस्ति। चमु अदने इति धातु, चमु भक्षणे, अदने इति भक्षणार्थक धातु अस्ति। चमति तत्र परस्मैपदी अस्ति तत्र धातु। अनन्तरं तत्र एवमस्ति, तत्र अम इति, ततः तत्र आ इति सामान्यतः तेन सह भवति। तेन सह आ इति उपसर्गाद् चमधातोः तत्र तत्र रूपमस्ति, परन्तु तत्र एक उपधा दीर्घः भवति। तत्र आचामति इति रूपं भवति। चमति आचामति इति रूपं भवति। आ उपसर्गः भवति चेत् तत्र चम इत्यस्य उपधा दीर्घः भवति, आचामति इति भवति। किञ्चित् म्यूट् करोतु। तत्र आचमनम् इत्यादि शब्दाः भवन्ति। तत्र पश्यतु, चमति चमतः चमन्ति, चमसि चमतः चमता, चमामि चमावः चमामः इति सिद्धरूपमस्ति। चमधातु, चमधातोः अपि एवमेवमस्ति। चमधातोः अपि ण्यत्तु प्रत्ययः चम या, अनन्तरं तत्र उपधावृद्धि चाम या चाम्य इति रूपं भवति। तत्र एवं भक्षणार्थं योग्यम् इत्यर्थे चाम्यम् इति शब्दः भवति। एवम् असूयुवपि रपि त्रपि चमश्च इति तत्र सूत्रम् इदानीम् अत्र सम्पन्नम्। एतस्य सूत्रस्य विवरणम् एतावदेव अस्ति। तदनन्तरं पुनः अग्रे गच्छामः वयम्। अग्रिमं सूत्रमस्ति अस्माकं पुरतः आनाय्यो अनित्ये इति अग्रिमं सूत्रम्। इतः परं 5-6 सूत्राणि सन्ति अस्मिन् प्रकरणे। तानि सर्वाणि सूत्राणि तत्र निपातनकार्यमेव विधीयते। तानि सूत्राणि निपातनकार्ये एव प्रवृत्तानि सन्ति। 5-6 सूत्राणि सन्ति, परन्तु सर्वत्र विधि नास्ति, निपातनमस्ति। सर्वेषां बहूनां शब्दानां निपातनमस्ति इतः आरभ्य अन्तपर्यन्तं कृदन्तकृत्यप्रकरणस्य कृदन्तकृत्य अन्तिमपर्यन्तं तदेव अस्ति। तत्र मुख्यतः तत्र किं भवति, निपातनमेव अत्र विषयः अस्ति। आनाय्यो अनित्ये इति अग्रिमं सूत्रं। तत्र सूत्रं भवतां पुरतः दृश्यते। आनाय्यो अनित्ये इति तत्र आनाय्यः इति प्रथमा एकवचनम्, अनित्ये इति सप्तमी एकवचनम्। आनाय्यः इति तत्र सप्तमी, आनाय्यः प्रथमान्तम्, अनन्तरम् अनित्ये इति सप्तमी। तत्र एवमस्ति। तत्र आनाय्यः इति शब्दस्य तत्र निपातनं क्रियते। आनाय्यः इति शब्दस्य निपातनं क्रियते। तत्र ण्यत् इति अनुवर्तते, ण्यत् इति अनुवर्तते, कृत् अनुवर्तते। अन्य सर्वं प्रत्ययः परश्च आद्युदात्तश्च कृत्याः धातोः एते सर्वे अधिकाराः तत्र भवन्ति। तदनन्तरं तत्र आनाय्यः इति निपात्यते। कस्मिन् अर्थे? अनित्ये अभिधेये, यत्र नित्यता विवक्षा नास्ति। नित्यतायाः विवक्षा नास्ति, अनित्ये अर्थे अनित्यार्थतां दर्शयति। यत्र नित्यविरुद्धं नित्यविपरीतम् अर्थं दर्शयति, तदेव अनित्ये अभिधेये। यत्र अनित्यार्थः यदा दर्शनीयः तत्र आङ्पूर्वक नी धातोः आङ्पूर्वाद् नयतेः ण्यत्, अनन्तरम् आय आदेशः च निपात्यते इति अस्ति।
अर्थात नयतेः आङ्पूर्वात् इति नयतेः आङ्पूर्वात् इत्युक्ते आङ्पूर्वक नयतेः नयतेः इत्युक्ते नी धातोः किं भवति आङ्पूर्वक नी धातोः किं निपात्यते ण्यत् प्रत्ययः अपि निपात्यते धातोः आय आदेशः च निपात्यते निपातद्वयं किम् अस्ति निपातनं किं निपात्यते अत्र प्रथमं तु ण्यत् प्रत्ययः निपात्यते तदनन्तरं धातोः आय आदेशः च निपात्यते इति निपातद्वयमस्ति तत्र किं तत्र ण्यत् अनन्तरम् एतत् तत्र रूपमस्ति आनाय्य इति रूपमस्ति आनाय्य इति रूपं भवति तत्र पश्यामः वयम् आनाय्य इत्यस्य किमस्ति आनाय्य तत्र दक्षिणाग्निविशेषः एव इदम् इति उक्तं तत्र दक्षिणाग्निविशेष एव इदम् इति अर्थात् दक्षिणाग्नि इति तत्र यागविषयः अस्ति यागे तत्र वस्तुतः त्रिप्रकारक अग्नयः भवन्ति एकं तु गार्ह्यपत्याग्नि इति एकमस्ति तदनन्तरम् आहवनीयाग्नि इति द्वितीयं भवति दक्षिणाग्नि इति तृतीयं भवति एवं यागसन्दर्भे यज्ञसन्दर्भे त्रिप्रकारक अग्नयः सन्ति गार्हपत्याग्नि आहवनीयाग्नि अनन्तरं दक्षिणाग्नि इति दक्षिणाग्नि इति एते सर्वे सततं तत्र किं भवति प्रज्वलितं भवति एते सर्वे सततं तत्र यज्ञसन्दर्भे प्रज्वलितं भवति तत्र वस्तुतः कश्चन नियमः अस्ति यदा यागे आहवनीयाग्निज्वालनं यद् भवति तद् गार्हपत्याग्नि इति अग्नि अस्ति ततः तस्य ज्वालनं भवति इति अस्ति आहवनीयाग्नि अस्ति तस्य ज्वालनं कुतः ततः गार्हपत्याग्नितः तत् करणीयम् इति अस्ति तर्हि एवमेवम् एकः संस्कारः अस्ति तत्रापि एवमस्ति दक्षिणाग्नि यदस्ति दक्षिणाग्नि तस्य संस्कारः तत्र गार्ह्यपत्याग्नितः भवति तदपि वैश्यकुलाद् अग्निम् आनीय तत्र दक्षिणाग्नौ स्थापयति इति भिन्नमस्ति तत्र सम्प्रदायः अस्ति तत्र एवमस्ति विषयः एवमस्ति तत्र दक्षिणाग्नि भवति तत्र दक्षिणाग्निविशेष एवेदं तदनन्तरं किमुक्तं स हि गार्हपत्याद् आनीयते स दक्षिणाग्नि कुतः आनीयते गार्हपत्याग्नितः आनीयते अनित्यश्च सतत अप्रज्वलनात् दक्षिणाग्नि तत्र सततं न ज्वलति तेन कारणेन तत्र यज्ञसन्दर्भे भवति तेन कारणेन तद् आनाय्यम् अस्ति इत्युक्ते अनित्यम् अस्ति अनित्यम् इत्यर्थे आनाय्य शब्दस्य प्रयोगः भवति आनाय्य अग्नि इति दक्षिणाग्नि आनाय्य अग्नि इत्युक्ते दक्षिणाग्नि इत्यर्थः तस्य कारणम् एतदस्ति तत् सततम् अप्रज्वलनात् इति अस्ति सततम् अप्रज्वलनात् अत्र पश्यतु स हि गार्हपत्याद् आनीयते अनियतश्च सततम् अप्रज्वलनात् इति अस्ति अर्थात् आनेयो अन्य इति तत्र एवं भवति तर्हि आनाय्य इति रूपं भवति आनाय्य अनित्ये अभिधेये अस्ति भवन्तः जानन्ति तत्र नीज प्रापणे इति धातु नी धातु नीज प्रापणे इति तदितः पूर्वमपि वयं दृष्टवन्तः नी इति धातु नीज प्रापणे नीञ प्रापणे पूर्वं वयं दृष्टवन्तः दृष्टधातुः अस्ति नयति इति नयते आत्मने उभयपदी अस्ति परस्मैपदी अनन्तरम् आत्मनेपदी अपि रूपम् अस्ति नीञ धातु तर्हि नी धातु ततः किं भवति इति वयं पश्यामः अत्र एतस्य सर्वं निपात्यते चेदपि किं निपात्यते इति उक्तं निपातनं नाम किमपि विशेषतया निपातनं भवत्येव आ इति अस्ति तदनन्तरं नी इति धातुः अस्ति तदनन्तरं यत् प्रत्ययः अस्ति आ इति उपसर्गः
उपसर्ग आङ् उपसर्गपूर्वक नी धातु नी धातोः तत्र किं भवति नी धातोः य इति ण्यत् प्रत्ययः तत्र एतत् क्रियते तदनन्तरं पुनः किं भवति तदनन्तरम् आय इति धातोः आय आदेशोऽपि तत्र निपात्यते आयादेशः भवति चेत् तत्र किं भवति आ अनन्तरं नी इत्यस्य स्थाने इकारस्य स्थाने आयादेशः तर्हि तर्हि किं भवति ना य इति भवति नी इत्यस्य स्थाने आय भवति चेत् नाय इति भवति तदनन्तरं तत्र या भवति पश्यतु आ नाय य इति भवति मिलित्वा आ ना य इति भवति आनाय्य इति भवति आनाय्य इति शब्दः अस्ति आनाय्यः इति पुनः तत्र सुप्रत्यये तदनन्तरं ऋत्वे विसर्गे रुप्रत्यये तत्र ऋत्वे ऋत्वे तदनन्तरं विसर्गे किं भवति एवं क्रमः भवति विसर्गे आनाय्यः इति रूपं भवति आनाय्यः इति रूपं तत्र आनाय्यः इति अग्निविशेषः अनित्यतां दर्शयति तत्र तस्य अर्थात् सततम् अग्नेः अनित्यता नाम किमस्ति आनाय्यः इति अग्निविशेषः तस्य अनित्यता नाम एवं स्वीकरणीयं सततम् अप्रज्वलनत्वात् इति सततम् अप्रज्वलनत्वात् इत्युक्ते तस्य सततं न प्रज्वालयति तत्र तेन कारणेन तत् सततम् अप्रज्वलनत्वात् आनाय्यः अग्नि इति उच्यते आनाय्यः अग्नि इति उच्यते तस्य नाम तावदेव अस्ति यदा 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 नित्यं भवति तत्र तत्र नित्यम् अर्थं तत्र यदा अनित्यार्थस्य अभिधेयत्वं नास्ति तर्हि तत्र आनेयः इति शब्दः भवति आनेयः इति शब्दः भवति पश्यतु तत्र आङ्पूर्वाद् नयतेः तदस्ति दक्षिणाग्निविशेषः एवेदं सहि गार्हपत्यादि नित्यश्च सततम् अप्रज्वलनत्वात् आनेयो अन्यः घटादिः आनेयः अन्यः तत्र किमस्ति एतत् सर्वं तत्र अस्ति मनोरमायाम् अस्ति यदा गार्हपत्यवन् नित्यधारणा अभावात् इति अर्थः अनित्यश्च इति सततम् अप्रज्वलनात् इति सततं धारणाभावात् इत्यर्थः तत्र एवमेवं तत्र तत्र पुनः वैदिकविषयाः तत्र उक्ताः सन्ति तत्र अहम् उक्तवान् तस्मिन् विषये एवम् अग्नित्रयमस्ति इत्यादिकम् एवं वैश्यकुलात् आनयति दक्षिणाग्नि इति तदनन्तरं पुनः किमस्ति प्रणाय तावदेव अस्ति रैट् तर्हि आनेयः इति भवति यत्र यत्र कः अर्थः नास्ति यत्र अनित्यार्थः अभिधेयः नास्ति तत्र तु किमस्ति आनेयः इति शब्दः भवति यदा आनेयः अन्यः घटादिः इति तत्र किं भवति आनेयः इत्यत्र गुणः भवति आ तदनन्तरम् उपसर्गपूर्वक नी धातु तस्मात् यत् प्रत्ययः आचूयत् इति तदनन्तरं सार्वधातुकगुणः तर्हि आनेयः नेयः इति शब्दम् अस्माभिः चेयं देयम् इत्यादि रूपं तु अस्माभिः दृष्टमस्ति तद्वत् अत्रापि करणीयमस्ति आनेयः अन्यः घटादिः इति तत्र सूत्रस्य अर्थः अस्ति रैट् एवम् अग्रिमं सूत्रमस्ति प्रणायो असम्मतौ इति अग्रिमं सूत्रं किं सूत्रमस्ति प्रणायौ असम्मतौ इति सूत्रम् प्रणायौ असम्मतौ 2889 प्रणायो असम्मतौ इति कति पदानि सन्ति पदद्वयमस्ति पूर्वमेव उक्तवान् सर्वं निपातनसूत्राणि अन्तिमपर्यन्तं निपातनमेव अस्ति एतैः निपातनैः सह कृतन्तकृत्यप्रकरणस्य समाप्तिः भवति प्रणायो असम्मतौ इति सूत्रम् प्रणायो असम्मतौ इति द्विपदं सूत्रम् एवमेवं समानमस्ति पूर्वं तु आनाय्य इति शब्दः आसीत् पूर्वं तु आनाय्य इति आसीत् अत्र प्रणाय्य इति अस्ति इत्युक्ते प्र उपसर्गपूर्वक नी धातु इति अस्ति असम्मतौ यत्र असम्मतिं दर्शयति असम्मति अर्थः भवति असम्मति सम्मति नाम किमस्ति सम्मति शब्दस्य अर्थद्वयमस्ति सम्मति इत्यस्य अर्थद्वयम्
सम्मति नाम सम्मननं सम्मति इति अस्ति। सम्मननं सम्मति इति अर्थात् प्रीतिविषयीभवनं कर्मव्यापारः इति अस्ति। तत्र प्रीतिविषय सम्मतिः सिद्धान्तकौमुद्यां पश्यतु। सम्मतिः प्रीतिविषयीभवनम् इति अस्ति। तत्र प्रीतेः विषयः भूत्वा यत्र कर्मनिष्ठा भवति तत् सम्मति इत्युच्यते। तदनन्तरं पुनः इतोपि एक सम्मति इति शब्दस्य अपरः अपि अर्थः अस्ति भोगेषु आदरोऽपि सम्मतिः। भोगेषु आदरः, भोगेषु इच्छा, भोगादिकं यदा उत्तमभोजनं कर्तुं वा तादृश भोगेषु आदरोऽपि सम्मतिः अस्ति। एतस्य विपरीतमस्ति असम्मति। अर्थात् प्रीतिविषयीभवनं यत्र नास्ति तद् असम्मति इति। अनन्तरं भोगेषु अनादरः असम्मति इति अस्ति। एतत् अर्थद्वयं तत्र अस्ति। तत्र किमस्ति एकं यः प्रीतिविषयः नास्ति सः असम्मतः असम्मतिः अस्ति। अनन्तरं भोगेषु यस्य अनादरः अस्ति तत्र तदा रुचिः नास्ति तत्रापि असम्मति इति एतस्य विपरीतं। सम्मति प्रतिपादितं न सम्मति असम्मति इति अस्माभिः ज्ञातव्यं। तत्र प्रणाय्यो न सम्मतिः असम्मतिः इति तत्र तस्य विग्रहवाक्यम् अथवा अविद्यमाना सम्मति द्वितीयः अर्थः। प्रथमः अर्थः किं भवति तत्र न सम्मतिः असम्मतिः, न सम्मतिः असम्मतिः अथवा अविद्यमाना सम्मतिः असम्मतिः इति एवं विग्रहद्वयं कर्तुं शक्नुमः। अविद्यमाना सम्मतिरपि असम्मतिः अस्ति। तदनन्तरं पुनः एवम् अस्ति तस्य अयम् असम्मतौ इति। तस्य अयम् असम्मतौ इति तत्र असम्मतौ इति सप्तमी एकवचनं। सप्तमी। तदनन्तरम् अग्रे किमस्ति प्रथमान्तमस्ति प्रणायः इति प्रथमान्तशब्दः। ण्यत् इति अनुवर्तते, कृत् इति अनुवर्तते, प्रत्ययः परश्च आद्युदात्तश्च कृत्याः धातोः एते सर्वे यथा पूर्वम् अधिकाराः। तर्हि तत्र उदाहरणं पश्यामः। किमस्ति प्रणायः चोरः इति। प्रणायः चोरः इति उदाहरणं। प्रणायः चोरः इत्युक्ते सः प्रीत्यनर्हः इत्यर्थः। प्रणायः चोरः इति सः प्रीतिपात्रं नास्ति इत्यर्थः। चोरः प्रीतिपात्रं नास्ति इति। प्रीतिविषयीभवनं सम्मति। प्रणायः चोरः इत्यत्र प्रीतिविषयः नास्ति, तस्य असम्मतिः अस्ति। असम्मतिं दर्शयति अत्र। प्रणायः इत्युक्ते प्रीत्यनर्हः चोरः इत्यर्थः। तत्र चोरस्य उपरि स चोरः प्रीतिपात्रं नास्ति इत्यर्थः। प्रणायः चोरः इत्युक्ते चोरः प्रीतेः पात्रं नास्ति इत्यर्थः इति एकम् उदाहरणं। तदनन्तरम् अपरम् उदाहरणं तदनन्तरं पश्यामः। अत्रापि एवमेवं विषयः अस्ति। ण्यत् प्रत्ययः इति निपात्यते। तदनन्तरम् ईकारस्य स्थाने आय आदेशः अपि अत्रापि प्री इत्यस्य ईकारस्य स्थाने आय आदेशः च निपात्यते। द्वयं विषयद्वयं किं भवति अत्र? एकं तु ण्यत् प्रत्ययः, तदनन्तरं पुनः आयादेशः इति द्वयम् अत्र विषयः अस्ति। तत्र धातुः अस्ति। कः धातुः अस्ति? तत्र प्र उपसर्गपूर्वक नी धातु अस्ति। प्र उपसर्गपूर्वक नी धातु तु अस्माभिः दृष्टमस्ति खलु, तर्हि पुनः द्रष्टव्यं नास्ति। प्र उपसर्गपूर्वक नी धातु एवं भवति। ण्यत् प्रत्ययः, तदनन्तरम् ईकारस्य स्थाने किं भवति? ईकारस्य स्थाने आय आदेशः। तर्हि प्रनाय इति भवति तत्र। तदनन्तरं तत्र किं भवति? तत्र प्रनाय रैट्। तदनन्तरम् अत्र भेदः अस्ति। तत्र नकारस्य णत्वं भवति। अट्कुप्पाङ्गणं व्यवायेपि इति सूत्रेण तत्र नकारः भवति। तर्हि प्र अनन्तरं न अनन्तरं य एवं प्रणाय इति रूपं भवति।
प्रणाय्य एवं प्रातिपदिकं भवति। प्रणाय्य इति प्रातिपदिकं भवति। प्रणाय्य इति प्रातिपदिकं भवति। तदनन्तरं पुनः तस्मात् सुप्रत्यये अनन्तरं प्रत्यय विसर्गे तत्र एवं प्रणाय्य इति रूपं भवति। एकं प्रणाय्यः चोरः इति अस्ति। प्रणाय्यः चोरः इति अस्ति। अपरमपि इतोपि एकम् उदाहरणम् अस्ति। प्रणाय्यः अन्तेवासी इति। यः गुरुकुले वसति, यदा हॉस्टेल मध्ये सर्वं ये निवसन्ति तैः प्रणाय्यैः भाव्यमस्ति। किमर्थम् इत्युक्ते प्रणाय्यः इत्युक्ते विरक्तः इत्यर्थः। अस्माकम् उत्तमभोजनं न प्राप्तम् इत्यादि कोलाहलः न करणीयः। पठनार्थम् आगच्छति चेत् पठनं करणीयं, भोजने रुचिः न भवेत्। प्रणाय्यः अन्तेवासी इति। अन्तेवासी इत्युक्ते कः अर्थः? तत्र भोगेषु अनादरः, भोगेषु अनादरः, विरक्तः इत्यर्थः। प्रणाय्यः अन्तेवासी इति। तत्र द्वितीयः अर्थः किं? भोगेषु आदरः सम्मतिः। अत्र असम्मतिः अस्ति। भोगेषु अनादरः इति असम्मति, विरक्तः इत्यर्थः। अन्तेवासी गुरुकुलेषु आश्रमेषु यः निवसन्ति ते कीदृशाः भवन्ति? प्रणाय्याः भवन्ति। किमर्थं? विरक्ताः ते। प्रणेयो अन्यः, अपरस्मिन् अर्थे प्रणेयः इति अस्ति, अर्थात् अन्यः। यत्र असम्मति अर्थः नास्ति तत्र तु प्र उपसर्गपूर्वक नी धातोः अचो यत् इति सूत्रेण यत् प्रत्ययः भवति। सार्वधातुकार्धधातुकयोः इति गुणे प्रणेयः नकारस्य नत्वे प्रणेयः इति रूपं भवति। तत्र एवं एवं रूपे भेदः अस्ति। सर्वं नीतिधातोः विषयः आसीत् अत्र उभयमपि। इदानीम् अग्रिमम् उदाहरणं वयं पश्यामः। अग्रिमं सूत्रमस्ति अस्माकं पुरतः। एतत् सूत्रं तावदेव वक्तव्यमस्ति। इदानीम् अग्रिमं सूत्रं 2890 पश्यतु। पाय्य सान्नाय्य निकाय्य किं किमस्ति? पाय्य सान्नाय्य निकाय्य धाय्य मानहविर्निवास समिधेनीषु इति सूत्रं। तत्र पश्यामः तत्र किं किम् अस्ति। पाय्य इति शब्दः, सान्नाय्य इति शब्दः, दीर्घं सूत्रमस्ति। पाय्य सान्नाय्य निकाय्य धाय्याः इति तत्र प्रथमं पदं मान हविः निवास सामिधेनी इति द्वितीयं पदं। तत्र कथं भवति सिद्ध? तत्र एवमस्ति। तत्र पाय्यं च सान्नाय्यं च निकाय्यश्च धाय्या च तेषाम् इतरेतरयोगद्वन्द्वः पाय सान्नाय्य निकाय्य धाय्याः इति। मानं च हविश्च निवासश्च सामिधेनी च तेषाम् इतरेतरयोगद्वन्द्वः मानहविर्निवास सामिधेन्यः तासु। तासु इति सप्तमी बहुवचनं, मानहविर्निवास सामधेनीषु इति। तर्हि प्रथमं पदं प्रथमा बहुवचनं, द्वितीयं पदं सप्तमी बहुवचनं, द्वितीयं पदं सप्तमी बहुवचनम्। एवं पदद्वयमस्ति तत्र। एतेषां पदानां तत्र निपातनं भवति। एतेषां पदानां निपातनं भवति कस्मिन् अर्थे? पाय्य इति मानार्थे पाय्य इति शब्दः, तदनन्तरं हविरर्थे सान्नाय्य इति शब्दः, पुनः किमस्ति? हविर् निवास निवासः इत्यर्थः न। निवासार्थे तत्र किमस्ति? निकाय इति शब्दः। सामिधेनी यज्ञसम्बन्धी विषयः, सामधेनी इत्यर्थे धाय्य इति शब्दः निपात्यते। एवं एतेषां शब्दानां निपातनम् अत्र क्रियते। पाय्य सान्नाय्य निकाय्य धाय्य इति। तत्र एतेषु अर्थेषु पश्यामः वयं। पश्यतु, पाय्यादयः शब्दाः निपात्यन्ते
यथासंख्यं माने हविषि निवासे सामिधेन्यां च अभिधेयायाम् इति अस्ति काशिका। काशिकायाम् अर्थः दत्तः अस्ति। कथमस्ति? पाय्यातयः शब्दाः निपात्यन्ते। पाय्यातयः शब्दाः तत्र निपात्यन्ते इति उक्तं तत्र। तत्र के शब्दाः पाय्यातयः? एते शब्दाः कस्मिन् अर्थे? माने, हविषि, निवासे, सामधेन्यां च अभिधेयायाम्। एतेषु अर्थेषु अभिधेयेषु एते शब्दाः तत्र तत्र निपात्यन्ते इति। तत्र एकैकं वयं पश्यामः। तत्र प्रथममस्ति तत्र मान, हविष, निवास, सामिधेनि अभिधेयेषु यथासंख्यं पाय्य, सान्नाय्य, निकाय, अनन्तरं धाय्य एते शब्दाः निपात्यन्ते। तर्हि वयं पश्यामः। प्रथमं तु मम सर्वेषां पुरतः प्रार्थना अस्ति। भवन्तः यावशक्यं शीघ्रम् उत्थानस्य अभ्यासं कुर्वन्तु। बहवः सप्तवादनोत्तरं वर्गं प्रति आगच्छन्ति। तर्हि किञ्चित् प्रातःकाले उत्थानं स्वास्थ्याय अपि सम्यक् भवति। किञ्चित् षड्वादनपर्यन्तम् उत्थाय सार्धषड्वादनपर्यन्तं किञ्चित् भ्रमणादिकं कृत्वा आगत्य पुनः वर्गस्य कृते उपविशति। इतोपि बोधनक्षमता दक्षता अधिका भवति। तदनन्तरं यावशक्यं वीडियो अपि आन् कृत्वा उपविशति। तर्हि भवताम् अभ्यासे महान् भेदः भवति। अवगमने तत्र सीरियस्नेस्, दक्षता अधिका भवति। अहं सर्वदा तद् वदामि। यदि वयं पुरतः वयं पश्यामः, अस्मान् कोऽपि पश्यति इति अस्ति, तर्हि अस्माकं दक्षता अधिका भवति। तेन लाभः अधिकः भवति। अन्यत् किमपि नास्ति। अहं सर्वदा भवतां लाभाय वदामि। अहं वारं वारं वदामि, अहं कमपि द्रष्टुमेव न शक्नोमि, कारणं मम पुरतः स्क्रीन् एव अस्ति। एवम् एकस्तम्भे द्वित्राणां मुखानि पश्यामि। अन्येषां मुखानि अहं तु कदापि न पश्यामि, बहून् अहं न दृष्टवान् च। परन्तु भवतां लाभाय पुनरपि मम निवेदनं, दक्षता अधिका भवति तेन कारणेन। अन्यथा किं भवति, अस्माकं मनः इतस्ततः भवति। एतत्तु अमिताभ बच्चन् अभिनेता अथवा ऋतिक् रोशन् चलनचित्रं नास्ति, तत्रैव ध्यानं भवितुम्। एतत्तु पुरातनानां पाणिनिप्रभृतीनां विषयः। तत्र एवं पुरातनचलनचित्रमिव भवति एतत्। तत्र अधिकरुचिः न भवति। तेन कारणेन किञ्चित् दक्षता सम्पादनाय किञ्चित् वयं यदि कुर्मः, लाभाय भवति इति केवलं एतेन कारणेन निरसितः भूत्वा श्वः आरभ्य अहं वर्गे न उपविशामि इति मा चिन्तयतु। एतत् केवलं मम एक किं वदामः, सजेशन् तावदेव। एषः न तु आदेशः, केवलं मम निर्देशः, सूचना अस्ति तावदेव। तस्मिन्नेव अर्थे, कारणम् अहं जानामि काश्चन गृहिण्यः अपि तत्र उपविष्टाः सन्ति। ताः कदाचित् गृहकार्याणि अपि कुर्वन्ति तस्मिन् समये, अहं जानामि। परन्तु यावच्छक्यम् इति तेन कारणेन उक्तवान्। अस्तु नाम, केचन सप्तवादनानन्तरम् आगच्छन्ति, तान् प्रति मम निवेदनं, भवन्तः अपि श्वः आरभ्य किञ्चित् अलार्म् स्थापयतु। सर्वेषां हस्ते मोबैल् इत्यादिकं भवति। 6 वादने वा 5:30 उत्तिष्ठतु, गो फॉर ए वॉक, अनन्तरम् आगच्छतु। बॉडी वार्म अप कृत्वा आगत्य उपविशतु व्याकरणपठनाय। एतदपि कुस्ती इव अस्ति। किञ्चित् अग्रे गच्छामः। वार्म अप बहु आवश्यकमस्ति। अग्रे इदानीं रैट्, केवलं किञ्चित् विनोदः अपि अस्ति इति चिन्तयतु। अत्र मीयते अनेन इति मानम् इति शब्दः। मानम् इति मीयते अनेन इति मानम् इति अस्ति। अत्र एवमस्ति, मा धातु, माङ्गमाने इति अस्ति। माङ्गमाने इति पश्यतु। अत्र जुहोत्यादिगणे अयं धातुः माङ्गमाने इति धातु। मिमीते, मिमाते, मिमते इति भवति। माङ्गमाने इति मेषर्, तत्र मिमीते इति शब्दः भवति। मिमीते आत्मनेपदी। मिमीते, मिमाते, मिमते, मापनं करोति इत्यर्थे एषः प्रयोगः भवति। तत्र तर्हि माङ्ग इति मूलधातु कथमस्ति? माङ्गमाने शब्दे च, माङ्गमाने शब्दे च। सः मिमीते इत्युक्ते सः शब्दं करोति इत्यपि अर्थः अस्ति। सः मिमीते इत्युक्ते शब्दं करोति इत्यपि अर्थः अस्ति। माङ्गमाने इति अस्ति। रैट्। तर्हि
माङ्गमाने इति धातोः अत्र किं किं भवति इति वयं पश्यामः। मीयते अनेन इति तत्र ण्यत्तु प्रत्ययः मी इति मा इति धातु तत्र पश्यामः। मा धातु अस्ति, मा धातोः माङ्गमाने इति अस्ति खलु, धातु कथमस्ति, मा इति धातु अस्ति। तर्हि मा इति धातु भवति चेत् मा इति धातु तदनन्तरं ण्यस्तु प्रत्ययः मा माने इति। अस्माकं किं रूपमस्ति अत्र, पाय्यम् इति मा य इति धातु, तर्हि ण्यत् मा ण्यत् निपातितमस्ति इदानीं। तदनन्तरम् इतोपि किं निपात्यते इत्युक्ते मा इति धातोः मकारस्य पकारोपि निपात्यते। अत्र पकारोपि निपात्यते। तर्हि किं भवति पश्यतु, पा इति भवति, मा इत्यस्य स्थाने प इति निपात्यते। मीयते अनेन इति पश्यतु, अत्र मीयते अनेन इति पाय्यं मानं ण्यत् धात्वादेः पत्वं च, धात्वादेः पत्वं च अर्थात् धातोः आदौ यः वर्णः, धातोः आदौ कः वर्णः अत्र मकारः, तस्य मकारस्य स्थाने किं भवति, पकारादेशः भवति। मकारस्य स्थाने मकारः पकारः भवति, निपात्यते, आदेशः न निपात्यते। तर्हि पा इति भवति, पा य इति भवति, पा य इति भवति, राइट। पा य इति स्थिते तत्र एकमस्ति, एकं सूत्रमस्ति, तत्र एक युक् इति आगमः भवति। अत्र युक् इति आगमः भवति, युक् आगमः भवति। तत्र तत्र आतो युक् इति सूत्रमस्ति, आतो युक् चिन्कृतोः इति, आतो युक् चिन्कृतोः इति तत्र सूत्रमस्ति। आतो युक् चिन्कृतोः इति सूत्रेण एक युक् आगमः भवति। एतत् सूत्रं भवताम् अवगमनाय भवतां पुरतः दर्शितवान् अस्मि। सूत्रमस्ति आतो युक् चिन्कृतोः इति, सप्तमाध्यायस्य सूत्रं। युक् इति आगमः विधीयते अनेन सूत्रेण, युक् इति आगमः विधीयते। तत्र आतो युक् इति अर्थात् आकारान्तस्य धातोः अङ्गस्य चिणि कृति ञिणिति परे इति अस्ति। नित्त नित्त परे कृति, निति निति परे कृत् प्रत्यय अर्थात् नित्त कृत नित्त कृत् प्रत्यये परे इत्यर्थः। कृति ञिणिति अर्थात् नित्त नित्त कृत् प्रत्यये परे किं भवति, चिण् प्रत्यये परे च किं भवति, आकारान्तस्य अङ्कस्य किं भवति, आकारान्तस्य अङ्कस्य किं भवति, युक् इति आगमः भवति, युगागमः भवति इति अस्ति। अत्र वयं पश्यामः, आकारान्त धातुः अस्ति, अनन्तरम् आकारान्त धातोः अनन्तरं नित् प्रत्ययः अस्ति। अत्र ण्यत् अस्ति खलु, नकारः इत् अस्ति, अनन्तरं कृत् प्रत्ययः अस्ति एषः। तेन कारणेन तत्र किं भवति, आकारान्तस्य अङ्कस्य युक् भवति। युक् इति वयं जानीमः, कित् अस्ति। कित् अस्ति चेत् कुत्र भवति, धातोः आदौ भवति वा अन्ते भवति वा, अन्ते भवति, अन्ते भवति। तर्हि युक् अनन्तरं य एवं भवति युक्कागमः। युक्कागमे अनुबन्धलोपः भवति। अनुबन्धलोपः भवति चेत् किम् अवशिष्येत, पा किम् अवशिष्येत, य इति अवशिष्येत। तदनन्तरं किमस्ति, अत्र ण्यत् य अस्ति। पश्यतु इदानीं किं जातं, प्रातिपदिकं पा पा य इति अभवत्। पश्यतु, पाय्य इति अभवत्। सुप्रत्ययः, सुप्रत्ययस्य पुनः अम् इति आदेशः, तदनन्तरं पूर्वरूपे तत्र किं रूपं भवति, पा पाय्यम् इति रूपं भवति, मानम् इत्यर्थे। मीयते अनेन इति तस्मिन्, इदानीम् अत्र कस्मिन् अर्थे अस्ति, तत्र अर्थः कः अस्ति धातोः, मानार्थे, मानार्थे पाय्यम् इति रूपमस्ति, मानार्थे पाय्यम्। यदा यस्य मापनं करोति इत्यर्थे पाय्यम् इति शब्दः निष्पद्यते, मानार्थे पाय्यम् इति एकं रूपम् अभवत्। इदानीं तत्र अग्रिमं रूपं किमस्ति तत् पश्यामः। द्वितीयमस्ति पाय्य सान्नाय्य इति अस्ति, सान्नाय्य इति अस्ति। सान्नाय्य इति तत्र सम्यक् नीयते इति
होमार्थम अग्निं प्रति इति सान्नाय्यं हविविशेषः। हविविशेषार्थे सान्नाय्यम् इति अस्ति। कस्मिन् अर्थे? सम्यक् नीयते इत्यर्थे। सम्यक् नीयते अर्थात् विधिपूर्वकं होमविशेषाय हविविशेषः हविविशेषः होमाय विधिपूर्वकम् आनयति इत्यर्थे सन्नाय्य इति शब्दः। विधिपूर्वकम् आनयति सन्नाय्य इति शब्दः भवति। तदेव सम्यक् नीयते होमार्थम् अग्निं प्रति इति सान्नाय्यं हविर्विशेषः। तत्र ण्यत्तपि तत्र किं किं निपातनमस्ति तत्र विषयत्रयं निपात्यते। ण्यत् आयादेशः समः दीर्घश्च निपात्यते। निपातत्रयं किं किं? ण्यत् प्रत्ययः निपात्यते, धातोः आय आदेशः निपात्यते, सम इति उपसर्गस्य दीर्घः अपि निपात्यते। एवं तत्र निपातः भवति। तत्र किं किं भवति इति साम इति भवति। सम इत्यस्य साम एवं साम सान्नाय्य इति रूपं भवति। सान्नाय्य इति तत्र किं किं भवति पश्यामः वयम् एकवारं प्रक्रियां पश्यामः। किं किम् अस्ति? मूलतः किमस्ति? सम उपसर्गपूर्वक किमस्ति? सम उपसर्गपूर्वक नी धातु, राइट? नी धातु तदनन्तरं य ण्यत् प्रत्ययः सम नी य। तर्हि प्रथमनिपातः जातः किं? ण्यत्। तदनन्तरं पुनः किमस्ति? सम आयादेशः तर्हि नाय इति भवति। नाय इति भवति। तदनन्तरं य। इदानीं द्वितीयः अपि अभवत्। द्वितीय निपातनम् अभवत्। सम नाय य इति अभवत्। तदनन्तरं किं भवति? धातोः दीर्घः अपि निपात्यते। तत्र धातोः दीर्घः निपात्यते चेत् किं भवति? न, सम इत्यस्य दीर्घः निपात्यते। तर्हि सा अनन्तरं म इति भवति। अनन्तरं किं भवति? पुनः यदस्ति नाय इति तु अस्ति एव तत्र। नाय अनन्तरं य इति भवति। पश्यतु, समनीय समनायय सामनायय। इदानीं मोनुस्वारः इति तत्र अनुस्वारः भवति। अनुस्वारस्य ययि परसवर्णः इति सूत्रेण तत्र किं भवति? परसवर्णः भवति। एवं सान्नाय्यः इति भवति। कथं? एवं साम इति भवति। अनन्तरं नाय इति भवति। तदनन्तरं य इति भवति। तदनन्तरम् अग्रे किं भवति? सूत्रं स्मरति खलु? किं सूत्रमस्ति? अनुस्वारस्य ययि परसवर्णः इति सूत्रेण अनुस्वारस्य स्थाने परसवर्णः भवति। नकारस्य सवर्णः नकारः एव भवति। सा डबल न ना य इति प्रातिपदिकं भवति। सान्नाय्य इति प्रातिपदिकं भवति। हविर्विशेषः सान्नाय्यः नाम हविर्विशेषः। पश्यतु कुतः कुत्र रूपम् आगतमस्ति इति पश्यतु। सम इति अस्ति उपसर्गः, नी धातु, तदनन्तरं ण्यत् प्रत्ययः, तस्मात् सान्नाय्य इति शब्दः निष्पद्यते। सान्नाय्यः इति अस्ति। सान्नाय्यम् इति किमस्ति? सान्नाय्यम् इति नपुंसकलिङ्गे अस्ति खलु? सुप्रत्यये अमादेशे पूर्वरूपे तत्र सान्नाय्यम् इति भवन्तः जानन्ति। तदिदानीं विवरणं करणीयं तथा नास्ति, रैट्? सान्नाय्यम् इति रूपमस्ति। अन्यथा एषः अर्थः नास्ति चेत् किं रूपं भवति? सान्नेयम् इति रूपं भवति। सन्नेयम् इति रूपं भवति। सन्नेयम् तत् किमपि नास्ति। नीति तत्र यत् प्रत्ययः, अनन्तरं सार्वधातुकगुणः, यत् पूर्वं यदा अस्माभिः उक्तं तदेव। सम नी या यत् प्रत्ययः गुणः भवति सम ने या, तदनन्तरं सन्नेय इति भवति। तृतीयम् उदाहरणमस्ति तत्र। न, तृतीयमस्ति किमस्ति? निवासः, निकायः इति। निवासः इत्यर्थे
पश्यामः निचीयते अस्मिन् धान्यादिकं निकायः निवासः वस्तुतः पश्यतु निवासः इत्युक्ते वस्तुतः अस्माकं गृहम् इत्यादि शब्दः तत्र निवासस्थानम् इत्यर्थे नास्ति यदा सर्वं धान्यादिकं संभरण यदा गृह्णाति धान्यादिकम् इति गृहमस्ति गृह्णाति तत्र संभरणं कृत्वा स्थापयति इत्यर्थे गृहम् इति शब्दः भवति यदा तद् उणादि प्रकरणं पश्यामः उणादि सूत्राणि अहं पश्यामि मम मनसि अस्ति एतद् अनन्तरम् उणादि सूत्राणाम् अध्ययनं करणीयमिति तत्र निचीयते अस्मिन् धान्यादिकं निचीयते इत्युक्ते संगृह्णाति इत्यर्थः निचीयते इत्यस्य कः अर्थः अधिकरणार्थे अस्ति अत्र निचीयते अस्मिन् धान्यादिकम् अर्थात् अस्मिन् स्थाने धान्यादिकं निचीयते निचीयते इत्युक्ते संग्रहं करोति इत्यर्थः निचीयते इति संग्रहणं करोति अस्मिन् स्थाने धान्यादिकम् इति निकायः निवासः इत्यर्थः तत्र तत्र कथं भवति इति पश्यामः तत्र नि उपसर्गपूर्वक ची धातु तस्मात् निकायः इति शब्दस्य निष्पत्ति निकायः नाम निवासः इत्यर्थः निकायः निवासः धातु अस्ति ची धातु ची इति धातु अस्ति चिन्यचयने नि उपसर्गपूर्वक एतदस्ति चिनोति चिनुतः चिन्वन्ति इति अस्ति चिन्यचयने एकनिमेषः अस्तु तदेव अस्ति चिन्यचयने इत्येव अस्ति तत्र चिनोति इति अस्ति तत्र धातुद्वयमस्ति अत्रापि एकं धातुः अस्ति एकनिमेषं न एतद् न चि चपयति इति भवति एतद् न तत्रैव अस्ति ची चिन्यचयने इति धातु उभयपदी अस्ति इति कृत्वा चिनोति इत्यपि रूपमस्ति चिनुते इत्यपि रूपमस्ति टु कलेक्ट टु सेलेक्ट टु पिक इत्यादि अर्थेषु तत्र चिन्यचयने इति धातुः अस्ति तर्हि अत्र कथं रूपस्य अत्र कथं भवति इति वयं पश्यामः अत्र एवमस्ति अत्र नि उपसर्गः नि इति उपसर्गः तदनन्तरं पुनः तस्मात् ची धातु ततः ण्यत् प्रत्ययः अत्र सिद्धान्तकौमुद्यां किं निचीयते अस्मिन् अधिकरणे अत्र किं किं निपात्यते अधिकरणे ण्यत् प्रत्यय अधिकरणार्थे ण्यत् प्रत्ययः निपात्यते आय आदेशः निपात्यते धात्वादेः कुत्वं च निपात्यते अत्र अधिकरणार्थः ण्यत् प्रत्ययः आय आदेशः धात्वादेः कुत्वम् एवं चत्वारः विषयाः अत्र सन्ति किं किम् अस्ति एकं तु अधिकरणार्थः कारणं तदपि निपातनीयं भवति कारणं ण्यत् प्रत्ययस्य तु भावार्थे कर्मार्थे भवति तर्हि अत्र अधिकरणमपि अर्थः अस्ति अधिकरणार्थे अस्ति ण्यत् प्रत्ययः तत्र अस्ति आय इति तत्र आदेशः तत्र अनुवर्तते धात्वादेः कुत्वं च निपात्यते एतावत् तत्र अनुवृत्ति अस्ति एतावत् निपातनम् अस्ति तत्र एतावत् निपातनम् अस्ति अधिकरणे ण्यत् आय धात्वादेः कुत्वं च निपात्यते तर्हि कथं भवति इति पश्यामः वयं धातु कः अस्ति कः धातुः अस्ति ची धातु तर्हि किं किम् अस्ति प्रथमं किं करणीयम् अस्माभिः तत्र ण्यत् प्रत्ययः आगतः अधिकरणार्थः आगतः तर्हि इदानीं धातोः किं भवति आयादेशः तर्हि किं भवति चा य इति भवति चाय इति भवति तदनन्तरं य इति भवति नि चाय इति भवति तदनन्तरं किमस्ति पुनः तदनन्तरम् अग्रे नि भवति तदनन्तरं पुनः किं भवति धात्वादेः कुत्वं तर्हि किं भवति का इति भवति का अनन्तरं किं भवति य काय य इति भवति पश्यतु नि काय य इति अभवत्
निकाय या अभवत् चेत् निका अनन्तरं निकाय इति प्रातिपदिकं भवति। निकाय इति प्रातिपदिकम्। निकाय इति प्रातिपदिकं भवति। तदनन्तरं पुनः किं भवति? निकाय निकायः इति अस्ति खलु, तर्हि सुप्रत्ययः, सुप्रत्ययस्य पुनः ऋत्वं, तदनन्तरं पुनः विसर्गः, तदनन्तरं विसर्गः, एवं निकायः इति रूपं भवति। निकायः इति रूपं भवति। निवासस्थानम् इत्यर्थः। निवासस्थानम् इत्यर्थे, निवासस्थानम् इत्यर्थे निकायः इति रूपं भवति। एवं एवं रूपसिद्धिः। तत्र अन्तिमम् उदाहरणमस्ति, तस्मिन् विषये अन्तिमम् उदाहरणमस्ति धीयते अनया समित् इति धाय्या ऋक्। ऋक् ऋक् इत्यर्थे सामिधेनि, सामिधेनि इत्यर्थे ऋक् सामि धीयते अनया इति अर्थात् एतस्य ऋचः उच्चारणेन सह समित् अर्पणं करोति इत्यर्थे तत्र धाय्या ऋक् इति अर्थात् ऋक् विशेषणमस्ति। धाय्या ऋक् एतस्याः ऋचः उच्चारणं भवति कस्मिन् समये? समित् अर्पणसमये, यज्ञे, यज्ञकुण्डे समितः अर्पणकाले धीयते अनया समित्, धीयते अनया समित्, धीयते अनया समित् यस्य कस्यापि हविरर्पणकाले एतस्याः ऋचः उच्चारणं करोति इत्यर्थे धाय्या ऋक् इति तत्र प्रयोगः अस्ति। तत्र धा धातुः अस्ति। धा धातोः इदं रूपं निष्पद्यते। धा इति धातु। तत्र एवमस्ति, तत्र धातुद्वयमस्ति। तत्र तत्र दधाति, धत्तः, दधति इति अस्ति। तत्र तत्र एवं एवं एतस्माद् जुहोत्यादिगणे उभयपदी धातु अस्ति। धत्ते ददाते इति धातु अस्ति। तस्माद् एतत् नास्ति। एकनिमेषः एतत् तदेव स एव धातुः अस्ति। पूर्वधातु, पूर्वोक्त मम संशयः जातः धा इति। तत्र धा इति एवमेवम् अस्ति। एतस्मिन् अर्थे एव अस्ति डुधान्यधारणपोषणयोः इत्यर्थे तत्र धा धातु। तस्मात् किं भवति? धा इति प्रक्रियाम् एकवारं पश्यामः। प्रक्रियां दृष्ट्वा वयम् अग्रे गच्छामः। एकनिमेषः। अत्र विशेषतया ण्यत् प्रत्ययः विधीयते। ण्यत् प्रत्ययः अस्ति, एकवारं पश्यामः। धाय्यार्घ, अत्र केवलम् एतदेव अस्ति। धा इति धातु, धा इति धातोः ण्यत् प्रत्ययः करणार्थे ण्यत् प्रत्ययः विधीयते। करणार्थे ण्यत् प्रत्ययः विधीयते। धा इति धातु, धा इति धातु करणार्थे ण्यत्, करणार्थे ण्यत्। तत्र ण्यत् अत्र अधिक निपातनं नास्ति। तेन पुनः धा आतो युक् चिन् कृतोः इति सूत्रेण तत्र युक् आगमः। धा अनन्तरं युक् अनन्तरं य इति आतो युक् चिन् कृतोः इति अस्ति। तद् वयं पूर्वं दृष्टवन्तः। तत् सूत्रम् अहं दर्शितवान्। तत्र आतो युक् चिन् कृतोः इति। तदनन्तरं पुनः था इति अवशिष्यते। धा अनन्तरं य युकागमस्य अनुबन्धलोपे तदनन्तरं या एवं भवति। तर्हि किं रूपं भवति? धाय्य इति भवति, इति प्रातिपदिकं भवति। धाय्य इति प्रातिपदिकं। धाय्य इति प्रातिपदिकात् तत्र किं भवति? स्तुप्रत्यये टाप् प्रत्ययः भवति। स्त्रीलिङ्गे अस्ति खलु, तत्र रूपमस्ति धाय्या इति अस्ति, ऋक् अस्ति। स्त्रीलिङ्गे इति कृत्वा धाय्या इति स्त्रीलिङ्गशब्दः, स्त्रीलिङ्गशब्दः इति कृत्वा किं भवति? तत्र टाप् प्रत्ययः भवति। टाप् प्रत्यये धाय्या इति प्रातिपदिकं भवति स्त्रीलिङ्गे। धाय्या
सुप्रत्ययः तस्य पुनः सुप्रत्ययस्य लोपः सुप्रत्ययस्य लोपः भवति सुप्रत्ययस्य लोपः भवति चेत् किं रूपम् अवशिष्यते धाया इति रूपं भवति इति प्रथम एकवचनं भवति धाया इति एवम् एतस्य सूत्रस्य विवरणमस्ति कस्य सूत्रस्य तत्र पाय्य सन्नाय्य अनन्तरं निकाय्य पाय्य सन्नाय्य निकाय्य ध्याय्य इति मान हविर्निवास सामधेनीषु इति सूत्रम् अत्र सम्पूर्णम् एतस्य सूत्रम् एतेन सूत्रेण सह वयम् अस्माकम् अद्यतनवर्गं वयम् अत्र समापयामः क्रतौ कुण्डपाय सञ्चायौ इति सूत्रमस्ति अग्रिमं सूत्रं तेन सूत्रेण सह वयं श्वः अस्माकं वर्गस्य आरम्भं कुर्मः समाप्तिं कुर्मः। सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः। मिलामः।